वन्दे ब्रह्मण्यतीर्थं शुभतमचरितं सेवितश्रीसमेतं शान्तं दान्तं महान्तं गुरुगुणभरितं योगिसङ्घैरुपेतं कामक्रोधाद्यतीतं कुमतिभिरजितं कल्मशाम्भोदिपोतं धीरं भूदेवगीतं शुभजनमहितं धन्यमान्यं विनीतम् माद्यान्मायी गजेन्द्रपञ्चवदनः प्रख्यातकीर्तिर्महान् श्रीमद्विट्ठलपादपद्ममधुफः सर्वेष्टचिन्तामणिः निर्व्याजोरुदयाकटाक्षलसितो ज्ञानादिभाग्योज्ज्वलः श्रीब्रह्मण्ययतीन्द्रमस्तकमणिः पायादपायात्स माम् बिभ्रत्काषाय चेलं विलसिततुलसीपङ्कजाक्षादिमालं धूताज्ञानाघजालं मृदुवचनकलं चारुसौन्दर्यशीलम् आर्तत्राणैकलोलं प्रणतिमुनिकुलं वैष्णवाघ्र्यानुकूलं ब्रह्मण्यार्यां दयालुं स्मितमुखकमलं सादरं तं भजेलम् यद्वृन्दावनदर्शनेन नितरां पापानि यान्तिक्षयं यद्वृन्दावनमृत्तिका सुविधृता तापत्रयध्वंसिनी यद्वृन्दावनसेवया भुवि जनः प्राप्नोति विद्यां सुखम् सर्वारिष्ठनिवृत्तयेस्तु स च मे ब्रह्मण्यतीर्थो गुरुः कुष्ठश्वेतोरुगुल्मक्षय भूतप्रेतग्रहोच्चाटनकुशलमहामन्त्रमूर्तिर्मुनीन्द्रः सर्वाभीष्टप्रधाता सरससुहृदयः पुण्यचारित्रनामा भूयाद्ब्रह्मण्यतीर्थो गुरुकुलतिलको भूयसे श्रेयसे मे इति श्रीव्यासराजपूज्यचरणविरचित श्रीब्रह्मण्यतीर्थ सम्पूर्णम् శ్రీకృష్ణాపణమస్తు